निशमय्य तवाथयानवार्थां वृषमाता पशुपालबालिका साः किमिदं कथं मितीमाः समवेताः परिदेविताय कुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः बत नः किमु दैवमेवमासीदिति तावद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिदो निमज्जयिष्ये श्रुतमित्याश्वसिता वधूरकार्षीः सविषादभरं सयांसमुच्चैर् अतिदूरं वनिताभिरीक्ष्यमाणः मृदुतद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोत वल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः नियमाय निमज्जवारिणी त्वाम् अभिवीक्षातरथेऽपि गान्धिनेयः विवशो जनि किमिदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसेद्दौघपरीतमालुलोके सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोत् अनुवृत्त्या पुलकावृतो ययौ तां किमु शीतलिमा महाजले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रसवासी पवनेश पाहि मां त्वम् निशमय्य तवाथयानवार्थां वृषमाता पशुपालबालिका